तत्र भाषा भाष्यते इति भाषा। भाषा नाम का? येन माध्यमेन अस्माकं व्यवहारः सम्भवति, अर्थात् येन माध्यमेन अस्माकं मनसि कृतः अर्थः, विवक्षितः अर्थः अन्येषां परेषां श्रोतॄणां मनसि अपि समानाकारः जायेत। समानाकारः यदि उत्पाद्येत तर्हि तन्माध्यमं भाषा इत्युच्यते। तत्र किं तन्माध्यमं? वस्तुतः अस्माभिः शब्दाः उच्चार्यन्ते। कः शब्दः? ध्वनिशब्दः, ध्वनिः एवं खलु। एवञ्च ध्वनिः एतादृशाः ध्वनयः ये भवन्ति ते ध्वनयः न शब्दाः, अपि तु अस्माकं कण्ठात् निर्गताः विशिष्टाः ध्वनयः ये वर्णात्मकाः भवन्ति, वर्णरूपाः। वर्णानां समुदायः एव भाषा भवति, परन्तु वर्णानां समुदायोपि अर्थवान् भवेत्, एवं खलु। एवञ्च वर्णानां काचित् आनुपूर्वी, आनुपूर्वी इत्युक्ते क्रमः, अनुक्रमः, समुदायः। एवञ्च यथा कथञ्चित् वर्णसमुदायः न शब्दः, यथा कथञ्चित् वर्णसमुदायेन अर्थः नैव बोध्यते, एवं खलु। एवञ्च वर्णसमुदायः तादृशः भवेत्, तत्र कश्चित् आकारः भवेत्। देयर इस् अ सीक्वेन्स्। वर्णमाला अस्ति, माला कीदृशी? आनुपूर्वी अस्ति। एवञ्च तत्र तस्याम् आनुपूर्व्यां नियत आनुपूर्वी काचिदस्ति, नियत आनुपूर्वीकवर्णसमुदायः, नियत आनुपूर्वीकवर्णसमुदायः अस्माभिः गृह्यते। ह्यः अस्माभिः दृष्टं वितौट् एनी ब्रेक् मध्ये तत्र अवकाशम् अवकाशं विना यद्वाक्यं लिखितं तत्र आनुपूर्वी वर्तते। परन्तु यावत्पर्यन्तं पदच्छेदः न क्रियते तावत् शब्दबोधः न भवति, तावत् अर्थबोधो न भवति, एवं खलु। अतएव चैनीभाषां वयम् अवगन्तुं न प्रभवामः। किमर्थं? वर्णाः श्रूयन्ते, आनुपूर्वी वर्तते। यथा चैनी भाषिकः तां भाषां शृणोति तथैव अस्माभिरपि श्रूयते, सेम्। सो अवर् किमुच्यते, श्रावणबोधः यः अस्ति, श्रावणप्रत्यक्षं, शब्दप्रत्यक्षं, तत्तु समानम्, ईक्वल्, एवं खलु। एवञ्च यः चैनीभाषां जानाति, यः चैनीभाषां न जानाति, द्वयोः मध्ये श्रावणप्रत्यक्षे कोऽपि भेदः नास्ति। एवञ्च वर्णक्रमः यथावत् द्वाभ्यामपि गृहीतः, परन्तु एकेन अर्थः गृहीतः, अपरेण अर्थः न गृहीतः। किमपि भाषते इति वयं चिन्तयामः, एवं। तर्हि किं तथा, किमर्थम् इति चेत् एकः पदानि जानाति, अपरः पदानि न जानाति। अतएव यदि अज्ञाता भाषा श्रूयते, केवलं वर्णसमुदायमात्रं श्रूयते। अत्र एतत् किमपि तत्र कुत्र तत्र मध्ये अवकाशः इति नैव ज्ञायते, एवं खलु। एवञ्च यत्र पदम् इति छेदः अस्माकं ज्ञायते तर्ह्येव पदार्थज्ञानं जायते। एवञ्च कस्यामपि भाषायाम् अनुस्यूततया वर्णोच्चारणेन अवकाशमन्तरा यदा वाक्यानि उच्यन्ते, मध्ये अस्माभिः स्वयं मनसि पदच्छेदः क्रियते। एतदेकम्, एतावत्पर्यन्तम् एकं पदम्, एतावत्पर्यन्तम् एकं पदम्, एकं पदम्, एकम्। अतएव कदाचित् पद्यानां श्लोकाः भवन्ति खलु। श्लोकाः भवन्ति चेत् यदि कुत्र छेदः करणीयः इति न ज्ञायते चेत् अर्थबोधो न भवति।
यदि पदच्छेदः न ज्ञायते तर्हि अर्थबोधो न जायते। किमिदं पदम् इति कदाचित् मनसि चिन्ता जायते। यदा पदच्छेदः ज्ञातः तर्हि अर्थज्ञानं जायते। तस्मात् पदच्छेदः प्रथमं मनसि भवेत्। एवञ्च पदज्ञानं विना भाषातः अर्थज्ञानं न जायते। तदेव मुख्यं कारणं। तर्हि पदज्ञानं प्रथममपेक्षते। एवञ्च वाक्यं श्रुतं चेत् भाषायाः कस्याश्चिदपि वाक्यं पदानुपूर्वी वर्णानुपूर्वी या वर्तते, वर्णानुपूर्वी वर्णक्रमः कश्चिदस्ति, तत्र पदज्ञानम् अपेक्षते। पदज्ञानानन्तरं किं भवति? अस्य पदस्य अयमर्थः इति अर्थज्ञानं जायते। अस्य पदस्य अयमर्थः, अस्य पदस्य अयमर्थः, अस्य पदस्य अयमर्थः। एकं वाक्यं स्वीकुर्मः। एकं वाक्यं कथयन्तु। वाक्यमुच्यताम्। अहं विद्यालयं गच्छामि। तर्हि अहं विद्यालयं गच्छामि इति यद् अवकाशम् अन्तरा लिख्यते तत्र संस्कृतज्ञः किं करोति? प्रथमम् अहमित्येतापर्यन्तम् एकं पदं विद्यालयम् इति पदं स्वयं करोति सः। अत्र एतत् श्रवणात् परम् अत्र कति पदानि सन्ति? 3 पदानि सन्ति। अहं कदा कथयामि अत्र 6 पदानि सन्ति। तथा चेत् अष्टौ पदानि सन्ति इति कथयामि। 8 पदानि सन्ति इति कथयामि। एवञ्च अहं विद्यालयं गच्छामि इति अत्र पदस्य डेफिनेशन् बहुविधं भवति। एकं सुप्तिङन्तं पदम् इति वयं जानीमः। सुबन्तं तिङन्तं वाक्ये मिनिमम् यूनिट् यद् भवति, so minimum unit which is inflected unit which you can use in a sentence to form a sentence, that is called pada. So that is formal definition of pada. Parantu atra pashyamaschet how many units are here which convey meaning to you. वयं कथयामः खलु प्रातिपदिकम् इति। अर्थवन्ति पदानि कति सन्ति? एवञ्च बोधकाले न केवलं सुप्तिगन्तं पदम् इति स्वीकुर्मः, परन्तु all minimum units which convey the meaning to you, those are words. Minimal meaningful unit वर्णानुपूर्वी। अत्र पश्यन्तु, गच्छामि इत्यत्र यूनिट् द्वयमस्ति। एकः अंशः गच्छ इति धातुः, गमधातुः, अपरः अंशः एषः प्रत्ययः। तर्हि एतत् एकं पदं, तथापि पदार्थदृष्ट्या एकं पदद्वयम् अत्र। अवगतम्? विद्यालय यत्र पश्यन्तु, अत्र एकं विद्या इति एकं यूनिट् वर्तते, आलय इत्यपरम्, अनन्तरं अम् इत्यस्ति खलु, एतत् अपरं यूनिट् अस्ति। एवं गाट् इट्? अहम् इत्यत्रापि एकं प्रातिपदिकं किञ्चित् अस्ति, सुप् इति सुप् अंशः अस्ति। एवञ्च एते अंशाः पृथक् अंशाः भवन्ति। एतैः अंशैः पदार्थज्ञानं जायते। एवञ्च पश्यत अत्र 1 2 3 4 5 6 7 एवञ्च अत्र वस्तुतः पदार्थज्ञानदृष्ट्या 7 अंशाः अस्माभिः द्रष्टव्याः। तत्रापि कदाचित्
एकैकस्य एक एव अर्थः इति नास्ति। एकम् उदाहरणं कथयामि। अत्र विभक्तिरस्ति, विभक्तिरस्ति खलु? का विभक्तिः? का विभक्तिः? प्रथमा द्वितीया? अत्र द्वितीया विभक्तिः। द्वितीया विभक्तिः। अत्र वचनं किम्? एकवचनं। द्वितीया विभक्तिः एकवचनम्, एवं खलु? तर्हि अत्र अनेन अम् इत्यनेन इट् इस् लोडेड्। अर्थद्वयं तत्र अस्ति, न तु एकः अर्थः। किम्? एकः अर्थः द्वितीया विभक्तेः यः अर्थः सः अर्थः एकः। वचनस्य कः अर्थः? एकवचनं। तर्हि सिंगुलर इत्युक्ते एकत्वसंख्यापि अर्थः। सो यु आर् इंडिकेटिंग दिस् इस् वन यूनिट, दिस् इस् एतद् एकमस्ति इति। न तु विद्यालयान् गच्छति, अपि तु विद्यालयं गच्छति। एवं मित्राणि पश्यति, मित्रं पश्यति, भेदः अस्ति। एवञ्च बहुवचनम् इति बहुवचनेन बहुत्वसंख्या बोध्यते, एकवचनेन एकत्वसंख्या बोध्यते। एवञ्च अत्र अर्थद्वयं वर्तते। एकं द्वितीया विभक्तेः अर्थः। अर्थः कः द्वितीया विभक्तेः? हाँ, कर्मार्थः, एवं खलु? कारकं, कर्मकारकम् अर्थः। अनन्तरं एकवचनस्य गाट् इट्? ये नावगतवन्तः हस्तम् उत्थापयन्तु। नावगतम्? अवगतम्? अत्र अस्य अंशस्य अर्थद्वयं विद्यते। एकम् एकवचनम्, एकत्वम् अर्थः, अपरः अंशः कर्म। यदि अहं विद्यालयान् इति कथयामि तदानीं वचनमात्रं परिवर्तते, परन्तु कर्म इति समानः अर्थः। अनन्तरं गच्छामि इत्यत्रापि यत् किम्? एकवचनं बहुवचनं वा? एकवचनं। तर्हि अत्र एकः अर्थः एकत्वम् इत्यस्ति। अनन्तरम् एतत् उत्तमपुरुषे एकवचनं। उत्तमपुरुषः अस्ति खलु? एवञ्च अयम् अत्र पुरुषः अपि भवद्भिः ज्ञातः उत्तमपुरुषः इति। सोऽपि अर्थः अत्र वर्तते। अन्यदेकम् उच्यते भवद्भिः। अयं प्रयोगः कीदृशः? कर्तरि। कर्तरि प्रयोगः इत्यस्ति खलु? कर्तरि प्रयोगः इत्यस्य अर्थं जानन्ति वा? कर्तरि अर्थे, कर्तृर्थे आख्यातस्य प्रयोगः इत्यर्थः। कर्तृर्थे एष प्रत्ययः आख्यातप्रत्ययः। कर्तरि अर्थे आख्यातप्रत्ययस्य प्रयोगः इत्यतः अयं कर्तरि प्रयोगः। इदं समग्रं वाक्यं कर्तरि प्रयोगे अस्ति इत्यर्थः। कः अर्थः? अत्र यत् वर्बल फॉर्म अस्ति, क्रियापदमस्ति, क्रियापदस्य यद् आख्यातप्रत्ययः वर्तते सः प्रत्ययः कर्तारं बोधयति इत्यर्थः। गाट् इट्? अवगतम्? एवञ्च अत्र कर्तापि अर्थः। वचनमस्ति, पुरुषः वर्तते, कर्ता वर्तते, अन्यत् किमस्ति? कालः अस्ति। यतः इदं वर्तमाने लट्, तर्हि अत्र कालः अपि अस्ति, वर्तमानकालः। तद् अयमपरः अंशः मया स्वीकृतः। अत्र गमधातोः धात्वर्थः कश्चिदस्ति। तत् धात्वर्थे अंशद्वयं भवति। किम् अंशद्वयं? किम् अंशद्वयं? ह्यः मया उक्तं। क्रिया नाम धात्वर्थस्य अर्थः क्रिया। क्रिया नाम भाष्यकारः कथयति पिण्डीकृत्य दर्शयितुम् अशक्या। यू कैनॉट एग्जिबिट एन एक्शन, you cannot describe an action, you cannot
स्पेसिफै दिस् इस् द एक्षन्। एवम् इदानीं पश्यतु, अहं व्याख्यानं करोमि। व्याख्यानं करोमि तत्र किं किम् अस्ति? मम मनसि किञ्चित् जायते, अनन्तरम् एवं वायुः गच्छति, एवं शब्दाः निस्सरन्ति, बहिर्निर्गच्छन्ति। परन्तु न केवलम् एतावत्, ऐ एम् यूसिङ्ग् मै हेण्ड्स्, मम हस्तपादचलनमस्ति, मुखे विकासः वर्तते, नेत्राणाम् उत्क्षेप विक्षेपणादिकम् अस्ति। सो आल् दिस्, एतत् सर्वं महत्य व्याख्यानम्। अवगतं? तर्हि एतत् सर्वम् अस्माभिः वर्णयितुं शक्यते वा? कदापि वर्णयितुं न शक्यते। अतः व्याख्यानं नाम परबोधानुकूलं यस्सर्वं व्यापारः जातं वर्तते, व्यापारस्य समुदायः, कलेक्षन्, तत्र कदाचित् हस्तस्य व्यापारः कदाचित् न भवेत्, एवं कदाचित् मौनं भवेत्, एवं तदपि व्याख्यानमेव। कदाचित् शब्दव्यापारः भवति, कदाचित् मुखात् किञ्चित् उच्यते, एवञ्च सर्वम् आहत्य बोर्ड् मध्ये लिख्यते, तदपि व्याख्यानमेव। तो बोर्ड मध्ये लेखनं व्याख्यानं नास्ति इति न वक्तव्यं, तदपि व्याख्यानमेव। सो आल् देट् वाट् ऐ एम् पर्फार्मिङ्ग् एक्षन् हियर्, तत्सर्वं क्रिया इत्युच्यते। क्रियायाम् एकं फलं भवति, अपरः सर्वोपि व्यापारः इत्युच्यते। फलं तद् डेड्लैन्, यावत् फलं जायते तावत् अहं समापयामि। फलं किं? भवतां मनसि बोधः जातश्चेत् तदा अहं मम व्यापारात् निवृत्ते। एवञ्च मम व्यापारात् निवृत्तिः तदैव भवति यदा फलं प्राप्यते। यथा भोजनं क्रियते अस्माभिः, भोजनं नाम यदा अस्माकम् अन्तः किञ्चित् आहारः प्रविशति, उदरं पूर्यते, तदानीं समापयामि, तावत्पर्यन्तं खादामि। अहं भोजनं करोमि, अहं भुञ्जे इत्यस्य अर्थः उदरपूरणपर्यन्तम् अहं भोजनं करोम्येव, व्यापारं करोम्येव कण्टिन्यूस्लि, तत्सर्वं भोजनम्। एवञ्च अत्र अंशद्वयं वर्तते क्रियायाम्। एकः अंशः व्यापारः, अपर अंशः फलम्। विद्यालयः इति विद्यालयं यदि भवन्तः एवमपि स्वीकुर्वन्ति, अत्र विद्यालयः इति एकः अंशः इति स्वीकृत्यापि, यथा वयं जानीमः विद्यालयः कः, विद्यायाः आलयः। यदि भवन्तः अन्तः प्रवेष्टुमिच्छन्ति, विद्यायाः आलयः, यत्र विद्यायाः स्थानं भवति, विद्यासम्बन्धी कार्याणि भवन्ति, तत्स्थानं विद्यालयः इति। एवञ्च समस्तपदस्य एकार्थी भावेन एकः अर्थः इति वक्तुं शक्यते, अथवा तत्र समस्तपदस्य विश्लेषणं कृत्वा एकैक अंशस्य एकैकः अर्थः तत्र सम्बन्धवर्णनम् इत्येवमपि कर्तुं शक्यते। तत् अत्र इदानीं किञ्चित् एकं यूनिट् इति स्वीकुर्मः। विद्यालयः इति वी नो दट् इट् इस् स्कूल्। तदनन्तरम् अत्र कति अंशाः सन्ति, कति अर्थाः सन्ति? सुप्रत्ययस्य प्रथमविभक्ति खलु? एकः एव एकत्वमर्थः। अन्यत् कर्तार्थः अस्ति वा? अस्ति? अस्तु, अस्ति इति स्वीकुर्मः इदानीम्। अस्तु, एवञ्च एतस्य अर्थं वयं जानीमः। एतस्य अर्थः कः? अहं कः? उत्तमपुरुषः। सर्वदा अहमेव उत्तमपुरुषः भवामि। अन्यः उत्तमपुरुषः न भवति। अस्तु, कश्चिदर्थः वर्तते, वयं जानीमः। एवञ्च एतानि पदस्य अंशाः भवन्ति। एकैकस्य अंशस्य कदाचित् एकः अर्थः, कदाचित् अर्थद्वयम् अर्थाः भवन्ति। एतत् प्रातिपदिकम् इत्युच्यते, एतत् प्रत्ययः इत्युच्यते, एवं खलु? प्रकृतिः प्रत्ययः। प्रकृतिरपि एकम् अर्थं बोधयति, प्रत्ययोपि अपरम् अर्थं बोधयति। प्रकृतिः कञ्चिदर्थं बोधयति, प्रत्ययः अपरमर्थं बोधयति। अत्र एते सर्वे प्रकृतिबोधिताः अर्थाः प्रकृतयः कण्टेण्ट् वर्ड् इत्युच्यते। सामान्यतः कण्टेण्ट् वर्ड्स् भवन्ति।
अर्थात् तत्र तस्य स्वतन्त्रः कश्चिदर्थः भवति, तस्य अर्थस्य उपयोगः तत् पदार्थः इत्युच्यते अस्माभिः, सः पदार्थः इत्युच्यते। एते अंशाः सन्ति खलु, प्रत्ययरूपाः अंशाः। एते अंशाः एतेषां पदार्थानां प्रातिपदिकार्थानाम् अथवा प्रकृत्यर्थानां मध्ये सम्बन्धं कल्पयन्ति। किं कल्पयन्ति? सम्बन्धं कल्पयन्ति। दे आर् कनेक्टिव्स्, सम्बन्धं परिकल्पयन्ति। अवगतम्? एवञ्च एकः अर्थः, यदि अहम् अत्र विभक्तिम् अनुपयुज्य अस्मत् विद्यालय गम इति कथयामि चेत् कोऽपि बोधः न जायते, जायते वा? सो यू कैन यूज योर ओन लैंग्वेज। नैन मलयालम जानन्ति वा? नैन स्कूलि पोवुम पोवुम पौन। सो तत्र प्रत्ययान् परित्यज्य केवलं धात्वंशं प्रातिपदिकान् वयं प्रयुञ्ज्महे तर्हि बोधः न जायते। अस्तु, परन्तु यदि सिंपल सेंटेंस स्वीकुर्वन्ति तर्हि बोधः जायते। वी कैन इमेजिन व्हाट इज पॉसिबल रिलेशन। परन्तु यदि कॉम्प्लेक्स सेंटेंस भवति, बहु महद्वाक्यं जायते, विषयः अपि न ज्ञातः, तर्हि अवश्यमेव तत्र कोऽपि बोधः न जायते। किं भवता उक्तम् इति वयं न जानीमः इत्येव कथयामः। तर्हि तत्र अवश्यं पदार्थज्ञानं यथा अपेक्षते, पदार्थज्ञानं यथा अपेक्षते तथा प्रत्ययार्थज्ञानमपि अपेक्षते। पदार्थज्ञानार्थं वयं कदाचित् वयं जानीमः न वयं न जानीमः, परन्तु चिन्ता नास्ति, तत् अस्य पदस्य अयमर्थः कः अर्थः इति वयं पृच्छामः। परन्तु भाषायाः ज्ञानं कदा जायते इत्युक्ते शब्दार्थज्ञानम् अन्तरापि प्रत्ययार्थज्ञानं भवति चेत् भाषाज्ञानं जातं। सो यु नो लैंग्वेज when you understand this part. प्रत्ययानां ज्ञानं भवति चेत् भाषा ज्ञाता इत्यर्थः। सो यु नो लैंग्वेज नौ। अवगतम्? इस् इट् ट्रू? सत्यं वा न वा? अवगतं मया किमुच्यते इति? यतः भाषायाः मलयाळं वा भवतु, कन्नडं वा भवतु, तेलुगु भाषा वा भवतु, तत्र प्रत्ययानां भेदः। यदि शब्दाः भवन्ति खलु, ते शब्दाः कदाचित् संस्कृताः स्वीकृताः, कदाचित् तस्य स्वीय भाषायाः शब्दाः भवन्ति। ते शब्दाः अस्माभिः क्रमशः ज्ञायन्ते। सो वी कैनॉट हैव एंटायर वोकैबुलरी इन अवर माइंड। क्रमशः जायते, प्रतिदिनं किञ्चित् नूतनः शब्दः एवञ्च तत्र एतदपेक्षया भाषाज्ञानं यदि किञ्चित् काचित् भाषा ज्ञातव्या तर्हि एतत् ज्ञातव्यम् अस्माभिः। तत्र विशिष्य तदर्थं व्याकरणं लिख्यते। व्याकरणं किमर्थं लिख्यते? एतदर्थं प्रत्ययज्ञानार्थं व्याकरणं लिख्यते, न तु शब्दज्ञानार्थम्। एवञ्च अत्र एते प्रत्ययाः ये भवन्ति ते सम्बन्धं बोधयन्ति, ते सम्बन्धं बोधयन्ति। अन्वयम् अन्ते कुर्मः। प्रथमम् अहमेवं कथयामि। अत्र अनेन वाक्येन वस्तुतः एतेन वाक्येन किम् उच्यते अस्माभिः? विवक्षितः अर्थः कः? विवक्षितः अर्थः कः? किं विद्यालय विषये कथयामः वयम्? आर् वि डिस्क्रैबिंग स्कूल? सो किम् अहम् इति अस्ति खलु, टेक् रामः इति कुर्वन्तु अथवा अहम् इति वा स्वीकुर्वन्तु। आर् वि डिस्क्रैबिंग द पर्सन देर्? नो। What we are describing? गमनम। यस, हेजिटेशन किमर्थम्? अवशिष्टं तदेव उत्तरम्। एवञ्च तत्र गमनस्य देयर इज एन इवेंट हैपनिंग, एका क्रिया जायते, क्रियायाः वर्णनम् अत्र क्रियते। एवं खलु?
अहं पचामि, अहं गच्छामि, अहं तिष्ठामि, अहम् उपविशामि, अहम् इति वाक्यं नास्ति। विद्यालयम् इति वाक्यं न भवति। अहं विद्यालयं गच्छामि, अहम् एतद् वाक्यं नास्ति। अहं काफ़ीं वाक्यं न भवति। अहं काफ़ीं किं करोति? पिबामि वाक्यम्। अहं काफ़ीं त्यजामि वाक्यम्। एवञ्च यत्किमपि वाक्यं भवतु तत्र क्रियामन्तरा वाक्यं पूर्णं न भवति। एवञ्च क्रिया प्रधाना भवति। क्रिया वाक्यस्य हृदयं भवति। क्रियाद्वारा क्रिया तत्र सेण्टर् पायिण्ट् इत्युच्यते खलु, केन्द्रं तद्भवति। अन्यत् सर्वं क्रियायाम् अन्वयं प्राप्नुवन्ति। अतएव अस्माकं कथम् आकाङ्क्षा जायते? गच्छामि, गच्छामि तत्र कः गच्छति इति प्रयोग आकाङ्क्षा न जायते। कुतः? गच्छामि इत्युक्ते अहम् इत्येव। ओके, अण्डर्स्टुड्। अस्तु, उदाहरणं गच्छति इति वाक्यं स्वीकुर्वन्तु। गच्छति, कः गच्छति? रामः गच्छति। अनन्तरं कुत्र गच्छति? विद्यालयं गच्छति। एवञ्च क्रियाद्वारेणैव आकाङ्क्षाः जायन्ते। क्रियां मध्ये कृत्वा आकाङ्क्षाः उत्पाद्यन्ते, तदनुगुणम् अस्माभिः अन्वयः क्रियते। एवञ्च अत्रापि एतमर्थं मनसि निधाय, एतमर्थं मनसि, अत्र सर्वे अन्ये पदार्थाः योज्यन्ते। एकम् उदाहरणम्, अत्र एषः अर्थः, अहमिति अर्थः अत्र अन्वीयते। अस्य च कः सम्बन्धः? अस्मिन् व्यापारे अयं कः भवति? किं करोति अयम्? अस्मिन् व्यापारे अयं किं करोति? गच्छति, सः एव गच्छति खलु। तर्हि कः सः? सो इदानीम् उदाहरणं, सीता वर्तते। सीतायाः रामः कः? भार्या। देयर इज अ रिलेशन। एवम् अस्य व्यापारस्य अयं कः? अयं कः? कर्ता। एवञ्च अस्य च कः सम्बन्धः इत्युक्ते, यथा सम्बन्धः उच्यते अस्माभिः, अत्र अहम् उपदिशामि, भवन्तः अत्र छात्रः, तर्हि आवयोः सम्बन्धः कः? भावः मध्ये अस्ति। एवम् अस्य व्यापारस्य अयं कः इत्युक्ते कर्ता। कर्ता इति यः सम्बन्धरूपः अंशः अस्ति, सः केन उक्तः? क्रिया उक्तः नास्ति। अत्र एषा क्रिया, एषः अहमिति अर्थः, अनयोः कश्चित् सम्बन्धः अस्ति। सः सम्बन्धः कर्ता, वयं जानीमः। परन्तु एतद् न ऊहितम् अस्माभिः। एषः सम्बन्धः ऊहया न उक्तम् अस्माभिः। शब्दः एव, वाक्यमेव एतं सम्बन्धं बोधयति। कुत्र बोधयति? अत्र पश्यन्तु, कुत्र अस्ति कर्ता इति? कर्ता इति अर्थः कुत्र लिखितः मया? अत्र एवं खलु। एवञ्च तर्हि एवम् आगच्छति, एवं गच्छति। अहमिति अंशः कर्तृसम्बन्धेन, कर्तृसम्बन्धद्वारा व्यापारे अन्वेति। एवञ्च इदं विशेषणम्, इदं विशेष्यम्, एतयोः विशेषणविशेष्यभावे कर्ता इति मध्ये सम्बन्धः। अवगतम्? इदम् अहमिति गच्छामि इत्यस्य विशेषणम्। अहमिति गच्छामि इत्यस्य विशेषणम्। अड्जेक्टिव्। अड्जेक्टिव् कथं भवति? एवं खलु। अड्जेक्टिव् अतएव अड्जेक्टिव् इति वर्ड् न मया उपयुज्यते। अड्जेक्टिव् इस् डिफ्रेण्ट् कान्सेप्ट्, विशेषणम् इति डिफ्रेण्ट् कान्सेप्ट्। विशेषणं भिन्नम्, अड्जेक्टिव् भिन्नम्, अड्वर्ब् भिन्नं, क्रियाविशेषणं भिन्नम्। इट् इस् नाट् एक्साक्ट्लि, देर् इस् नो मैचिङ्ग्। अतएव विशेषणमिति चिन्तितं। विशेषणं नाम यद्विशिनष्टि तद्विशेषणं, यद्विशिनष्टि तद्विशेषणं। यत् एकं पदार्थम् अन्येभ्यः भेदयति तद्विशेषणम्।
रामः रामः कः इति पृष्टे दाशरथिः रामः। दाशरथिः इति यद् दीयते, यदधिकं योज्यते, तेन रामस्य अन्यरामेभ्यः वैशिष्ट्यं प्राप्तम्। एषः परशुरामः नास्ति, अपि तु दाशरथिः रामः। एवञ्च दाशरथिः इति पदं रामम् अन्येभ्यः रामेभ्यः विशिनष्टि, तस्मात् इदं विशेषणं। यत्सर्वं वाक्ये यत्सर्वं किञ्चित् अन्यं पदार्थम् अन्येभ्यः विशिनष्टि तद्विशेषणं। तत् गुणरूपेण स्वयं गुणीभूय अप्रधानीभूत्वा अन्यस्मिन् अर्थे प्रधाने अर्थे स्वात्मानं समर्पयति। दाशरथिः इत्यस्य स्वातन्त्र्येण कोऽपि अर्थः वर्तते, परन्तु तस्य तात्पर्यं कुत्र अस्ति इत्युक्ते रामस्य बोधने। एवञ्च रामे स्वात्मानं समर्पयति स्वयं गुणीभूय, अत एव सः गुणः इत्युच्यते, अप्रधानम् इत्युच्यते, विशेषणम् इत्युच्यते। अवगतम्? एवञ्च अत्र प्रधानः कः इत्युक्ते गच्छामि इति धातुना क्रियापदेन बोध्यमाना क्रिया वाक्ये प्रधानम्। एतत् विशेषणं तस्य। केन रूपेण विशेषणं? कर्तृरूपेण विशेषणं। कर्ता इत्यर्थः आख्यातप्रत्ययेन बोधितः। एवमेव विद्यालयम् इत्यत्रापि विद्यालयः इति यः अंशः सोऽपि क्रियायां विशेषणं। सोऽपि अस्यां क्रियायां प्रधानक्रियायां विशेषणं। केन रूपेण विशेषणं? विद्यालयः किं भवति? कर्म भवति। एवञ्च विद्यालयः अत्र एतत् कर्म बोधयति, सत्यं? द्वितीया एवं बाणचिह्नः ज्ञातः। विद्यालयः अनेन कर्मरूपेण अर्थेन अर्थद्वारा व्यापारे अन्वेति। एवञ्च इदं कर्म व्यापारस्य, अयं कर्ता। अन्यत् सर्वं किञ्चित् दूरे स्थापयन्तु। एवञ्च अस्मिन् वाक्ये इदं वाक्यं एतद् विशेषणद्वयेन युक्ता काचित् क्रिया इदानीम् अस्माभिः अनेन वाक्येन बोध्यते। एवञ्च विशेषणविशेष्यभावापन्नः कश्चित् बोधः अस्माकं मनसि जातः। अत्र इदमपि विशेषणम्, इदमपि विशेषणम्। एतत् अयं प्रत्ययः, अयमपि प्रत्ययः किं करोति? मध्ये सम्बन्धमात्रं बोधयति, सम्बन्धं बोधयति। फलव्यापारयोः आश्रयः कर्ता इति स्वीकार्ये तत्र कर्ता विशेषं भवति, व्यापारः फलं च उभे विशेषणं भवति। एवं स्वीकार्ये अत्र कोऽपि दोषः अस्ति। अधुना भवता उक्तं तत्र अहमिति कर्ता विशेषणं गच्छामि इति विशेषणं, परन्तु आख्याते यदि अस्माकं मतिराख्याते भवति चेदेवं भवति। यदि अहम् एवं पश्यामि व्यापाराख्यः क्रियाश्रयः कर्ता इति स्वीकारे कर्ता भवति विशेषं, व्यापारः भवति विशेषणम्। एवं स्वीकारे काचित् क्षतिः अस्ति वा इति मम शङ्का। कापि क्षतिः नास्ति। एतत् सर्वं विभिन्ना दृष्टिः। किं पश्यति भवान्? मोबैल्। अहमपि मोबैल् एव पश्यामि। भवान् इतः पश्यति, अहम् इतः पश्यामि। अवगतं? तावदेव। एवमेव भेदः। So same thing, you are looking at same thing. So one stand like this, another person is standing like this, and he तावदेव भेदः। विशेषणविशेषभावस्तु वर्तते एव। किं विशेषणं किं विशेषम् इति किञ्चित् परिवर्तनं शक्यं। तत्तु दृष्टिभेदेन मात्रम्।
स्वसिद्धान्तभेदेन दृष्टिभेदेन मात्रं तत्तु तत्र विचारः कृतः एवमेव किमर्थं करणीयम् अन्यरूपेण किमर्थं न स्वीकर्तुं शक्यते इत्यादि विचाराः तु सन्त्येव भवान् जानाति अयं शङ्का अस्ति किमर्थम् एवं स्वीकरणीयम् अस्माभिः न तथा नियमः कोऽपि नास्ति हा तथा एवमेव इति नास्ति मया एकः सिद्धान्तः मया अत्र प्रतिपादितः केवलं हा तथा वा तथा चेत् एतद् वैयाकरणानां which module is better one when I start something which part I should focus on first of all हा तत्तु कथयामि तत्र अवश्यम् अस्माभिः विमतिरेव नास्ति क्रिया आकाङ्क्षा क्रियातयो भवन्ति अतः क्रिया प्रथमं गृहीतव्या तत्र क्रियाद्वारा सर्वेषां सम्बन्धं संस्थाप्य अन्ते एण्ड् नोड् इत्युच्यते खलु तत्तु कदाचित् क्रियायामेव परिसमापयितुं शक्यते अथवा क्रियां स्वीकृत्य प्रथमान्तार्थे इट्स् नाट् क्रियाकर्ता कदाचित् यदि इदमेव मया विद्यालयः गम्यते इति स्वीक्रियताम् मया किञ्चित् वेगेन गच्छामि मया विद्यालयः गम्यते अस्मिन् वाक्ये अस्माद् वाक्यात् मत्कर्तृक गमनानुकूल गमनजन्यफलाश्रयः विद्यालयः एवञ्च विद्यालयः तत्र प्रधानः भवति अवगतम् यतः नामिनल् यद्वर्तते प्रथमान्तत्वेन यद् उपस्थाप्यते तत् प्रधानमिति काचित् कल्पना वर्तते तदपेक्षया वस्तुतः अतः मया मध्ये स्थितम् इर्रेस्पेक्टिव् आफ् युवर् प्रयोग धात्वर्थः प्रधानः यतः आकाङ्क्षा धात्वर्थमाश्रित्येव भवति सर्वे अन्ये पदार्थाः क्रियायामेव परिसमाप्यन्ते तस्मात् एवं स्वीकारः उचितः तद् अनुकूलं भवति अग्रे गच्छामि एवञ्च अन्यत् सर्वं भवन्तः चिन्तयन्तु एकत्वम् इत्यस्ति अत्र एकः कः एकत्वं कुत्र अन्वयति हा वचनं पश्यतु अत्र सी हियर् एकत्वम् अस्ति एतदेकम् एकदेकत्वम् एतद् अग्रीमेण्ट् दर्शनार्थं दिस् इस् काल्ड् अग्रीमेण्ट् इत्युक्ते अत्र अन्वयः करणीयः इति इण्डिकेट् करणार्थं यस् समानाधिकरणम् एकमेव अर्थम् एतद्वयं सूचयति इति अथवा बोधयति इत्यस्य अधिकरणम् इत्युक्ते अत्र समानम् अधिकरणं वाच्यं ययोः द्वयोः पदयोः तत् समानाधिकरणम् अधिकरणम् इत्युक्ते एतत् वाच्यं अर्थः समानः द्वयोरपि तस्मात् समानाधिकरणम् एतद् द्योतयितुम् अत्र यदि अहं विद्यालयं गच्छामः समीचीनं वाक्यं वयं विद्यालयं गच्छामि किमर्थम् अत्र अस्ति खलु एकत्वं तत् एतद्वयं निर्वहति हा वैदिकरण्यमस्ति चेत् तद्वाक्यं निर्वोढुं न शक्यते एवञ्च एतत् जातम् एवम् एतत् पुरुषः अपि अत्र यः पुरुषः स एव पुरुषः अत्र वर्तते तत् जातम् अनन्तरं कर्ता इति तु यो अस्माभिः स्वीकृतम् अनन्तरं वर्तमानकालः कस्य वर्तमानकालः क्रियायाः वर्तमानकालः अयं यः कालः अत्र बोधितः सः क्रियायाम् एवञ्च कः वर्तमानकाले वर्तते क्रिया वर्तमानकाले जायते वर्तमानकालीना क्रिया इति बोधः जायते अस्माकम् अवगतम् अन्यत् सर्वं वयम् इदानीं न चिन्तयामः एवञ्च यत्किमपि वाक्यं स्वीक्रियतां तत्र अन्ये सर्वेपि पदार्थाः क्रियां परित्यज्य ये केऽपि पदार्थाः सन्ति ते विशेषणीभूय क्रियायाम् अन्वयन्ते विशेषणीभूय क्रियायामेव परिसमाप्यन्ते
एवञ्च एवं बोधः जायते। तर्हि अत्र यदपेक्षितं संस्कृतज्ञाः न भवन्ति चेत् तर्हि एवम् अन्वयः उच्यते चेत् सर्वं ते अवगच्छन्ति। वस्तुतः भाषाज्ञानं कुत्र कष्टतरं भवति इत्युक्ते अन्वयबोधे एव, न तु शब्द। यतः यू हैव डिक्शनरीज, शब्दस्य अशब्दस्य अयमर्थः, अस्य शब्दस्य कः अर्थः इति चेत् ओपन द डिक्शनरी यू विल गेट, परन्तु मीनिंग तथापि नावगतं। प्रत्येकमपि पदार्थम् अहं जानामि, परन्तु व्हाट इज मीनिंग, इंटेंडेड मीनिंग न ज्ञातम् इति कथम् उच्यते? किमर्थं? अन्वयः न जातः। एवञ्च अन्वयः एव पदार्थानां परस्परम् अन्वयः विशेषणविशेष्यभावः इति यदुच्यते तदेव क्लिष्टतरम्। तद्यदि तत्र यदि असिस्टेन्स् दीयते तर्हि अन्यत् सर्वम् अवगम्यते। यन्त्रेण तदेव क्रियते। इदानीम् अस्माकं यन्त्रेण किं क्रियते? वी आर् प्रोजेक्टिङ्ग् विशेषणविशेष्यभावः। एतत् सर्वं कथं ज्ञायते इत्युक्ते एतत् सर्वं व्याकरणे वर्तते। एवम् अन्वयः करणीयः इति वयं जानीमः। यदि ते नियमाः सम्यक् व्यवस्थापिताः तर्हि तेन तान् नियमान् आश्रित्य यन्त्रं कार्यं करोति। अवगतम्? इदानीम् अहं किञ्चित् तदेव उक्तं मया। यन्त्रं कथं कार्यं करोति, कथं बोधः जायते। तत्र किञ्चित् पृष्ठतः गच्छामः। वाक्यं दत्तं चेत् प्रथमं पदच्छेदः, पदज्ञानम् अत एव उच्यते पदज्ञानं तु करणम्। यदि पदज्ञानं नास्ति वाक्यज्ञाने सत्यपि शाब्दबोधो न जायते। अवगतं वा एतत्? गाट् इट्? यदि कश्चित् चैनी भाषां वदति, अहं जानामि एतेन वाक्यमेव प्रयुक्तमिति, तद्वाक्यं शृणोमि अहं जानामि वाक्यज्ञानं जातं मम, तथापि अहं नावगच्छामि। किमर्थमित्युक्ते चैनी भाषायाः पदज्ञानं नास्ति मम। यदि पदज्ञाने सत्यपि कदाचित् एकं पदम् इति ज्ञाने सति अवश्यं पदार्थज्ञानं जायते। ततः यथा मया उक्तम्, अहं विद्यालयं गच्छामि इति सर्वे पदार्थाः ज्ञाताः एकैकस्मात् पदात्, तथा पदार्थज्ञानं जायते। पदात् पदार्थज्ञानं कथं जायते? तत् वी हैव कन्वेन्शन। रूढ्या वा शक्त्या वा रूढ्या किम् उच्यते खलु अस्माभिः। तत् देयर इज अ कनेक्शन। इदं पदम् अयमर्थः, इदं पदम् अयमर्थः, इदं पदम् अयमर्थः इति। घटः इति पदम् अयमर्थः, पटः इति पदम् अयमर्थः। एवं वयं जानीमः। एतत् कोशः भवति। तस्मात् रूढ्या पदात् पदार्थज्ञानं। तदनन्तरं पदार्थानां मध्ये यः अन्वयः वर्तते तस्य अन्वयस्य बोधः प्रत्ययैः कार्यते। प्रत्ययार्थद्वारा दर्शितं मया। एषः एकः प्रत्ययः, एषः एकः प्रत्ययः, एषः एकः प्रत्ययः। प्रत्ययार्थद्वारा पदार्थानां मध्ये विद्यमानः सम्बन्धः अस्माभिः ज्ञायते। एवञ्च सः एव अन्वयः इत्युच्यते। अयमेव वाक्यार्थः। वाक्यार्थः कः? अहमिति न वाक्यार्थः, विद्यालयः इति न वाक्यार्थः, अपितु गच्छामि इत्यपि न वाक्यार्थः, अपितु अहं विद्यालयं गच्छामि इत्यत्र त्रयाणां पदार्थानां मध्ये यः विशेषणविशेष्यभावापन्नः सम्बन्धः अन्वयः स एव वाक्यार्थः। ओन्ली दट् पार्ट इज वाक्यार्थः। अन्ये सर्वे पदार्थाः। पदार्थाः पूर्वं ज्ञायन्ते, वाक्यार्थः शब्देन ज्ञायते, वाक्येन ज्ञायते। पदस्य अर्थः पूर्वमेव गृहीतः। अहमिति पदस्य अर्थः पूर्वमेव गृहीतः, विद्यालयः इति पदस्य अर्थः पूर्वमेव गृहीतः, परन्तु गच्छामि इत्यस्यापि गमधातोः अर्थः पूर्वमेव गृहीतः। वयं जानीमः पूर्वं, परन्तु अहं विद्यालयं गच्छामि इति त्रयाणां यः सम्बन्धः वर्तते सः सम्बन्धः अनेनैव वाक्येन बोधितः। तस्मात् सः सम्बन्धः
अन्वयरूपः विशेषणविशेष्यभावरूपः अन्वयरूपः वाक्यार्थः नूतनः, सः अभिनवः, पूर्वं न ज्ञातः, इदानीं वाक्याज्ञातः, तद्बोध एव शाब्दबोधः इत्युच्यते। तर्हि इदानीं 10 निमेषाणां समयो विद्यते मम। किञ्चित् अन्यं विषयं स्वीकर्तुम् इच्छामि, परन्तु यदि प्रश्नाः सन्ति प्रश्नान् प्रथमं गृह्णामि। न सन्ति प्रश्नाः? सर्वम् अवगतं? सर्वम् अवदातं? नावगतं? नावगतं चेत् किं नावगतम् इति उच्यताम्, अथवा किं नावगतम् इति कथं, कदाचित् तदपि नावगतं चेत् कथं वक्तव्यम्? सो एतावत् उच्यताम् ऐ एम् नाट् क्लियर् इत्युच्यतां, तर्हि कस्मिन् अंशे इति दर्श्यताम्। आचार्यात् पादमादत्ते पादं शिष्यस्वमेधया पादं सब्रह्मचारिभ्यः पादं कालक्रमेण च। एतावत्पर्यन्तं विशेषविशेषभावः इत्युक्ते नामपदयोः मध्ये चिन्तयामः। अधुना कर्ता अनन्तक्रिययोः मध्ये विशेषविशेषभावसम्बन्धः इति भवति। विशेषविशेषभावः अन्यसम्बन्धः? विशेषणविशेष्यभावः इति अन्यसम्बन्धः नास्ति। विशेषणविशेष्यभावः इति तु मया उक्तं खलु, गुणप्रधानभावः। एकः गुणः भवति, अपरः प्रधानः भवति। तत्र केन रूपेण गुणः भवति चेत् कर्तृरूपेण गुणः भवति, कर्मरूपेण गुणः भवति इति सः सम्बन्धः विशिष्य उच्यते अस्माभिः। अन्वयः इत्युक्ते एव एकं कथयामि। अन्वयः इत्युक्ते सम्बन्धः। सम्बन्धः सर्वत्र गुणप्रधानमाश्रित्य भवति इति नास्ति नियमः। सर्वत्र गुणप्रधानमाश्रित्य भवति इति नास्ति नियमः। यथा दम्पत्योः सम्बन्धः गुणप्रधानमाश्रित्य न भवति। कदाचित् सो इट्स् कल्चरल यू हैव दैट कल्चर, ओके, लीव इट। सामान्यतः उक्तं यतः सा अर्धाङ्गिनी भवति, तत्र गुणप्रधानमाश्रित्य न भवति। इट् इस् इक्वल, समानयोः सम्बन्धः। For the time being you take this, okay? You understand this? तत्र कर्ता क्रिययोः मध्ये विशेषविशेषभावः अस्ति इति यदा वयम् अङ्गीकुर्मः, सुन्दरः रामः इति पदयोः मध्ये कीदृशसम्बन्धः इति वक्तुं शक्नुमः? तत्रापि विशेषविशेषः तदेव अहं किञ्चित् विवृणोमि। एवं सम्बन्धः अस्ति इत्येतावता विशेषणविशेषभावः भवति इति नास्ति नियमः। तद् गुणप्रधानभावः न अस्ति इति नास्ति नियमः। यथा मया इदानीम् एकम् उदाहरणम् उक्तम्। एवं संयोगः, अनयोः संयोगः जातः, अत्र गुणप्रधानभावः नास्ति। परन्तु यदि अयं सम्बन्धः, अत्रापि संयोगः अस्ति, इदानीम् ईषद् गुणप्रधानभावः आगतः। कुतः? एषः आश्रयः एतद् आश्रितं भवति। एषः आश्रयः आधाराधेयभावः अस्ति। एवं सर्वत्र संयोगः भवति चेत् आधाराधेयभावः अस्ति इति नास्ति नियमः। परन्तु कदाचित् क्वचित् आधाराधेयभावः भवति संयोगे सति। एवमस्ति खलु? एवमेव सम्बन्धः अस्ति इत्येतावता द्वयोः विशेषणविशेषभावः इति नास्ति नियमः। यत्र यथा मालायां मणिद्वयोः सम्बन्धः गुणप्रधानभावेन न भवति, एकः गुणः अपरः प्रधानः इति नास्ति, परन्तु लाकेट् भवति चेत् एकः प्रधानः भवति। एवञ्च गुणप्रधानभावः तत्रैव भवति यत्र एकः तत्र बोधे विशिष्टतया भासते, अपरः तस्य गुणान् बोधयति। यथा रामः सुन्दरः रामः इत्यत्र द्वयोः सम्बन्धः अस्ति इति जानीमः। गुणप्रधानभावः अस्ति, सम्बन्धः अस्ति, गुणप्रधानभावः अस्ति। रामः विशेषणं वा सुन्दरः इति विशेषणं वा? सुन्दरः इति विशेषणं। किमर्थं तथा? आश्रयः इति उच्च अथवा
रामं विशिनष्टि, रामः सुन्दरं न विशिनष्टि अपि तु रामः रामं सुन्दरः इति विशेषणं विशिनष्टि, तस्मात् एतद् विशेषणम्, एतद् विशेष्यं, विशेषणविशेष्यभावः तत्र वर्तते। तत्र कीदृशः विशेषणविशेष्यभावः अस्ति इत्युक्ते तत् समानाधिकरणविशेषणविशेष्यभावः इत्युच्यते। सः विशेषणविशेष्यभावः समानाधिकरण, एकमेव अर्थं सुन्दरः इति कः, राम एव, रामः कः, राम एव, वैयधिकरण्यं नास्ति तयोः। अवगतम्? एवम् एवम् एवं तत् किञ्चित् अग्रे गच्छामः। परन्तु यत्र विशेषणद्वयं भवति, विशेषणं भवति, तत्र विशेषणः विशेषणं विशेष्यम् इत्यनयोः समानाधिकरण्यं भवति चेत् तत् समानाधिकरणविशेषणविशेष्यभावः इत्युच्यते। अवगतं? तत्र समानाधिकरणविशेष्यविशेषणभावः यत्र भवति तयोर्मध्ये, तयोरर्थयोः मध्ये अभेदसम्बन्धः, अभेदसम्बन्धेन विशेषणविशेष्यभावः तत्र वर्तते। अवगतं? यत्र समानाधिकरण्यं नास्ति, यत्र समानाधिकरण्यं नास्ति, ययोः अर्थयोः एकवाच्यवाचित्वं नास्ति, एकं वाच्यमेव न बोधयन्ति, तत्र तयोः पदयोः मध्ये वैयधिकरण्यं वर्तते। वैयधिकरण्यं यत्र वर्तते तत्र मध्ये यः सम्बन्धः सः सम्बन्धः भेदसम्बन्धः भवति। विशेषणविशेष्यभावः अस्ति, भेदसम्बन्धेन विशेषणविशेष्यभावः भवति। सः अभेदः तत्र भवति, अपि तु अभेदातिरिक्तः कश्चित् सम्बन्धः तत्र भवति। अभेदातिरिक्तः कः सम्बन्धः इत्युक्ते सर्वे बहुप्रकाराः सम्बन्धाः सन्ति, भेदसम्बन्धाः। तत्र कश्चित् सम्बन्धः कारकसम्बन्धः। यथा अनयोः विद्यालयव्यापारयोः मध्ये ये विद्यालयः इति यः अर्थः स एव व्यापारः नास्ति, व्यापारः भिन्नः, विद्यालयः भिन्नः। व्यापारः क्रिया भवति, विद्यालयः किञ्चित् स्थानं भवति। एवञ्च अनयोः अर्थयोः नास्ति समानवाच्यवाचित्वम्, एक एव अर्थः नास्ति, अयमर्थः भिन्नः, अयमर्थः भिन्नः। अनयोः अर्थयोः परन्तु विशेषणविशेषभावः अस्ति। एतद्विशेषणम् एतत् विशेष्यं केन सम्बन्धेन, भेदसम्बन्धेन। सम्बन्धः कः, सः सम्बन्धः कः इत्युक्ते कर्मसम्बन्धः। एवञ्च कर्मसम्बन्धद्वारा इदम् अस्मिन् विशेषणं। सुन्दरः रामः इत्यत्र अभेदसम्बन्धद्वारा रामे सुन्दरः इति विशेषणम्। अवगतम्? प्रश्नः उत्तरितः? हाँ, अभेदसम्बन्धः विशेषणविशेषः तत्र रामः सुन्दरः इत्यत्र अत्र हाँ भेदसम्बन्धः। तत्र भेदसम्बन्धः इदानीम् अयं समीचीनः प्रश्नः। तत्र अहं किञ्चित् निरूपयामि, सम्बन्धविषये किञ्चित् कथयामि। The whole exercise is to understand the relation. सम्बन्धः। सम्बन्धः कारकमिति किमर्थं स्वीकृतम् इति चेत् कारकसम्बन्धः क्रिया न ज्ञायते। सम्बन्धः अभेदसम्बन्धः भेदसम्बन्धः। Can't be seen? Can you hear? Can you hear? Yes. सम्बन्धः द्विविधः, अभेदः भेदः, भेदः द्विविधः, कारकसम्बन्धः कारकेतरसम्बन्धः। क्लियर्? एवञ्च भेदसम्बन्धः कारकसम्बन्धः इति भवति, कारकेतरसम्बन्धाश्च सन्ति।
वाक्ये अस्माभिः वाक्ये यत्किमपि वाक्यं स्वीक्रियतां तत्र एतत्त्रयमेव भवति। यद्वा अभेदसम्बन्धः अथवा कारकसम्बन्धः अथवा कारकेतरसम्बन्धः। रामः सुन्दरः इत्यनयोर्मध्ये अभेदसम्बन्धः। यत्र समानाधिकरणविशेषणानि यानि भवन्ति सर्वत्रापि, यथा रामः सुन्दरः दाशरथी रामः, सुन्दरः दाशरथी रामः, गहनं वनं दण्डकं गच्छति। तत्र समानाधिकरणानि यानि सर्वाणि विशेषणानि भवन्ति तत् कर्तृविशेषणं वा भवतु, कर्मविशेषणानि वा भवन्तु, करणविशेषणानि भवन्तु। तीक्ष्णेन बाणेन हतवान्, तीक्ष्णेन बाणेन, तयोः अभेदसम्बन्धः। तीक्ष्णस्य बाणस्य च, तीक्ष्णः कः? बाण एव। समानाधिकरणविशेषणानाम् अभेदसम्बन्धेन अन्वयः। अन्यत्र कुत्र इत्युक्ते रामः मास्तु, बोर् भवति कियत् माता रुचिरं पचति, रुचिरं पचति। रुचिरम् इत्यस्ति खलु क्रियाविशेषणं, तदपि क्रियायाम् अभेदेन अन्वयति। किमर्थं? रुचिरं किं तत्र? फलं रुचिरं, यद् रिसल्ट् आगतं पाकक्रियया तत् अत्यन्तं रुचिरं भवति। तस्मात् रुचिरम् इति यद्वर्तते तत् अभेदेन फले अन्वयति। रामः वेगेन गच्छति अथवा वेगेन गच्छति, तत्र वेगः इति यद्वर्तते तद्विशेषणं व्यापारे अन्वयति। अवगतं? तत्र धात्वर्थः द्विधा, यद् कश्चित् व्यापारः कश्चित् भवति, अपरं किञ्चित् फलं भवति। कदाचित् क्रियाविशेषणं व्यापारस्य विशेषणं भवति, कदाचित् फलस्य विशेषणं भवति। फलस्य विशेषणं वा भवतु, व्यापारस्य विशेषणं वा भवतु, अभेदसम्बन्धेन भवति। अवगतम्? अन्य कारकसम्बन्धान् वयं जानीमः, परन्तु यत्किमपि कारकं भवतु तत् कारकं भेदसम्बन्धेन क्रियायाम् अन्वयति। सम्बन्धः कः? कर्तृसम्बन्धः वा भवतु, कर्मसम्बन्धो वा भवतु, एते सम्बन्धाः भेदसम्बन्धाः कारकसम्बन्धाः भवन्ति। कारकेतरसम्बन्धाश्च विद्यन्ते, कारकेतरसम्बन्धाः अपि सन्ति। ते सम्बन्धाः कुत्र? एकम् उदाहरणं यच्छन्ति। कारकेतरसम्बन्धस्य उदाहरणं। सीतया सह वनं गच्छति, समीचीनं। सीतया सह वनं गच्छति। सह इति यत् सीतया सह इत्यस्ति खलु, तत्र अयं कारकेतरसम्बन्धः। कुत्र अन्वयः अस्य? सीतया सह क्रियायाम् अन्वयः। सह इत्यस्य क्रियायाम् सीतया सह रामः गच्छति उत रामः सीतया सह गच्छति? ट्रिकी क्वश्चन्। नावगतम्? पश्यन्तु, एवम् एतादृश सामान्य वाक्ये एव किम् उत्तरम् इति कथम् अन्वयः इति वयं कदाचित् विभ्रान्ताः भवेम। एवम् अस्माकम् एतादृश प्राजेक्ट् निर्माणकाले सहस्रशः उदाहरणानि प्राप्तानि, यत्र अस्माभिः अन्वयः कथं करणीयः इत्यत्रैव घण्टाः यापिताः। यदि एकं वाक्यम् अतः अस्मिन् सप्ताहे एवं स्वीकृत्य शिवा अथवा मुनाली, तत् अस्ति खलु अस्माकं ट्यागिङ्ग् स्कीम् इत्यस्ति खलु, ट्यागिङ्ग् स्कीम् इति, यस्, दीयतां पार्ट् आफ् द वर्क्शाप्। तत्र वाक्यानि भवन्तः यस्मात् कस्मादपि स्वीकुर्वन्तु। तानि बृहद्वाक्यानि स्वीकृत्य कथम् अन्वयः इति एकवारं प्रयत्नं कुर्वन्तु। तदानीं भवतां तत्र किमुच्यते, तत्र अस्य पृष्ठतः परिश्रमः कः इति ज्ञायते। सोऽपि यदि ज्ञायते तर्हि फलस्य पृष्ठतः परिश्रमः ज्ञायते चेत् फलस्य सौन्दर्यं, फलस्य माधुर्यं जायते। सो यु विल् गेट् द टेस्ट् आफ् द रिसल्ट्।
यः गृहं निर्माति तस्य गृहं बहु सुन्दरं भवति तस्य कृते। अन्ये ये गृहस्य निर्माणे ये यानि कष्टानि भवन्ति तानि कष्टानि एव गच्छन्ति, गृहस्य सौन्दर्यं तेपि अनुभवन्ति। तस्मात् यु एन्जाय् दिस्, एन्जाय् द रिसल्ट् आफ् दिस् होल् एण्टर्प्रैस्। विद्वान् एव विजानाति, विद्वज्जनपुरुषः। अतः कदाचित् भवतां कृते किञ्चित् अस्माभिः कष्टं दीयते, तत् कष्टं सह्यतां, तेन सौन्दर्यं ज्ञायते। ओके, क्वश्चन्। तत्तु बहु मल्टिपल् यथा अहं दुग्धं पीत्वा शालां गच्छामि, पीत्वा गच्छामि इत्यनयोः मध्ये। रामे गच्छति सति रामे गते सति गोषु दोक्ष्यमाणासु सत्सु एवं जायते। सो एवं बहुविधसम्बन्धाः अस्माकं मनसि जायन्ते। तत् अस्माकं अन्यभाषास्वपि एते सम्बन्धाः अस्माभिः। एवञ्च यदि भवन्तः एतादृशं किञ्चित् यन्त्रं स्वीकृत्य प्रयोगं कृत्वा यदि किञ्चित् उदाहरणानि नयन्ति तर्हि एव्री डे युवर् क्लास्रूम् विल् बि ए लैव् क्लास्रूम्। तेन छात्राः अपि किञ्चित् नूतनं प्रतिदिनं भवद्भिः नेतुं शक्यते। नूतनं प्रतिदिनं विनूतनं किञ्चित् दातुं शक्यते। एतावदुक्त्वा अहं विरमामि, मम समयः जातः। यस् यस् नोक्तं तत्र एषा चर्चा बहु दीर्घा चर्चा, परन्तु तत्र रामः सीतया सह गच्छति। रामः लक्ष्मणेन सह सीतां नयति। तदानीं सह इत्यत् कुत्र अन्वयति? कर्मणा सह योज्यते। रामः सीतया सह गच्छति इत्युक्ते सीतापि कर्त्री जायते, सापि एकः कर्ता क्रियायां। रामः सीतया सह लक्ष्मणं नयति इत्यत्र अप्रधानः भवति। कर्मणि कदाचित् कर्तरि अप्रधानः भवति, कदाचित् कर्मणि। रामः दक्षिणया सह वस्त्रं ददाति। दक्षिणा तदानीं कर्म जायते, एवं खलु? कर्म दक्षिणा कर्म जायते। एवञ्च क्वचित् कर्तृ भवति, क्वचित् कर्म जायते, क्वचित् अपादानं, क्वचित् सम्प्रदानम्। अपादानसम्प्रदानानि उदाहरणानि मया न दृष्टानि, परन्तु अल्पानि उदाहरणानि सन्ति। क्वचित् अधिकरणं भवति। एवं सर्वेषु कारकेषु सह इति योजयितुं शक्यते। तस्मात् कारकेण सह इव तत्र अन्वयः इति केषाञ्चिन् मतम्। विवक्षकारकाणि भवन्ति। तस्मात् येन कारकेण सह तत् अप्रधानरूपेण अन्वयति तत् कारकं तद्भवति इति एकम् उत्तरम्। अपरम् उत्तरं तथा नास्ति। एतत् क्रियायामेव तस्य अन्वयः, क्रियायामेव तस्य अन्वयः वक्तव्यः इति अपरं मतमपि अस्ति, अपरं मतमपि विद्यते।